तच्चम्योरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवेहं स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदेः शञ्चतुष्पदेः ॐ शान्ति शान्ति शान्तिः निगसेध गणपते गणेशो त्वामाहुर्विप्रातमं कवीनां नरते त्वदः महमर्कन्मगवान् चित्रमान् च महागणाधिपतिर्देवतायै नमो नमः ॐ गजाननं भूतगणाधिसेवितं कपित्वजम्बोफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम् ओम आपोहिष्टामजोपवहस्तानमुच्छेदधातनः महेरणाय चक्षुषे यो पश्यवतमोरजः तस्य भाजे अतनः उषतीरीवमासरः तस्मा आरङ्घमामवः यस्य क्षया जिन्वदः आपो जनदाचनः महागणाधिपतिर्देवतायै नमो नमः शुद्धोदकेन स्नानं समर्पयामि स्नानान्तरेषु शुद्ध आचमनेयं समर्पयामि ओम कुंकुमं शोभनं दिव्यं सर्वदा मंगलप्रदं मया नीतं महादेवे तुभ्यं दास्यामि शाम्भवे अलङ्कारार्धाः अमेव गन्धाः सुगन्धाः इमे अक्षिताः सन्ताक्षिताः इमानि पुष्पाणि च पुष्पाणि सकल आराधनमये स्वच्छदः शोभनमस्तु महागणाधिपतिर्देवतायै नमो नमः श्रीगन्धं परिकल्पयामि कुङ्कुमा